लिया अंजलि में, तरहत्थी में, दाहिना हाथ के तरहत्थी में। आओ जल ले जाओ, उनको दियो। कहियो ओम अपवित्रो पवित्रो वा सर्वावस्थां गतो वा यः समरेत पुण्डिकाक्षं स अभ्यंतरः शुचि शुचि। जय मां गंगा। अपना शरीर पर छीटू। मंत्र बाजू। ओम भू र भुवः स्वः तत्स विदु वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम खंग ब्रह्म पुनातु सर्वत्र सगरे छीट दियो। दहिना हाथ के अनामिका अंगुली में कुश धारण करूं। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। फूल लिया कल जोरू। ओम विश्वानि देवः सवितः तुरितानि प्रासुवः यद्भद्रं तन् आसुवः। ॐ भद्रं कुणवे शृणुयाम देवा भद्रं पश्येयक्ष्मीयजत्रः स्त्रै अङ्गै तुष्टवानसः तुनिभ्यः देशमे विदेभितहि यद्यायुः। ॐ स्वस्ति नः इन्द्रो वृद्धसर्व स्वस्ति नः पूजा विश्ववेदा स्वस्ति नः आस्था अक्षरो अरिष्टनेमि स्वस्ति नः बृहस्पति ददातु। ॐ आनो भद्रा कृपतो यन्तु विश्वतः अद्व्यासो अभृदास उद्विदः देवानो यथा सद्विद अश्नं प्रयावो रक्षितारो दिवे दिवे। ॐ सनो मित्र संवरुणः सनो भवतु अरिमः सनः इन्द्रो बृहस्पति सनः विष्णु उरुक्रमा। ॐ गणानां त्वं गणपतिवं हवामहे प्रीणां त्वं प्रीपतिवं हवामहे निधीनां त्वं निधिपतिवं हवामहे। वसुमम् आहं जाने गर्भधमा तुमजासि गर्भधमा। ॐ दौ शान्ति अंतरिक्षुभं शान्तिः पृथिवी शान्ति आपः शान्ति औषध्य शान्ति वनस्पत्य शान्ति विश्वदेवा ब्रह्म शान्ति सर्वगुं शान्ति वनस्पत्य शान्ति देवा शान्ति सामा शान्ति यदि। ॐ शान्तिः शान्तिः शान्तिः। कलश पर दऽ दियौ। दहिना हाथ लऽ कऽ बामा हाथ में जल लू। कुश वाला उंगली लऽ कऽ जल स्पर्श करू आ जखन स्वाहा कहबै तखन ओ जल मुँह में जेबाक चाही अन्दर, बुझि गेलियै? आ कऽ कऽ आना करबै अपने चलि जेतै। हँ, मुँह में आ केने रहबै, आना करबै तऽ भीतर चलि जेतै ने। ओम अमृत उपस्थनम असि स्वाहा। फेर लिअ। ओम अमृत अभिधानम असि स्वाहा। ओम सत्यम यशः श्रीमय श्री श्रीतम स्वाहा। दहिना हाथ के पांचों उंगली जल में डुबाओ, एना कहो। ओम भू पुनातु शीर्षे।